अद्वैत सत्यम् अद्वितीय सत्यम् अद्वैत सत्यम् अद्वितीय सत्यम् इदं नित्य सत्यं सर्वव्यापक सत्यम् इदं नित्य सत्यं सर्वव्यापक सत्यं चिदानंद रूपं शिवोऽहं शिवोऽहं चिदानंद रूपं शिवोऽहं शिवोऽहं नित्यानंद रूपं शिवोऽहं शिवोऽहं नित्यानंद रूपं शिवोऽहं शिवोऽहं चिदानंद रूपं शिवोऽहं शिवोऽहं चिदानंद रूपं शिवोऽहं शिवोऽहं नित्यानंद रूपं शिवोऽहं शिवोऽहं नित्यानंद रूपं शिवोऽहं शिवोऽहं चिदानंद रूपं शिवोऽहं शिवोऽहं चिदानंद रूपं शिवोऽहं शिवोऽहं पूर्णत्वशास्त्रेण अपरोक्षज्ञानं पूर्णत्वशास्त्रेण अपरोक्षज्ञानं ब्रह्मैव सत्यम् एकैकसत्यं ब्रह्मैव सत्यम् एकैव सत्यं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं शुद्धस्वरूपं सत्यस्वरूपं शुद्धस्वरूपं सत्यस्वरूपं परब्रह्मरूपं निराकाररूपं परब्रह्मरूपं निराकाररूपं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं अद्वैत सत्यम् अद्वितीय सत्यम् अद्वैत सत्यम् अद्वितीय सत्यम् इदं नित्य सत्यं सर्वव्यापक सत्यम् इदं नित्य सत्यं सर्वव्यापक सत्यं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं पूर्णत्वशास्त्रेण अपरोक्षज्ञानं पूर्णत्वशास्त्रेण अपरोक्षज्ञानं ब्रह्मैव सत्यम् एकैकसत्यं ब्रह्मैव सत्यम् एकैव सत्यं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं शुद्धस्वरूपं सत्यस्वरूपं शुद्धस्वरूपं सत्यस्वरूपं परब्रह्मरूपं निराकाररूपं परब्रह्मरूपं निराकाररूपं
चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं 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 शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं नित्यानन्दरूपं शिवोऽहं शिवोऽहं अहमेवाहं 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 शिवोऽहं शिवोऽहम्